श्रीविनायक अष्टोत्तरशतनामस्तोत्रम् विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो विद्विजप्रियः अग्निगर्वच्छिदीन्द्रश्रीप्रदो वाणीप्रदायकः सर्वसिद्धिप्रदः सर्वतनय सर्वरीप्रियः सर्वात्मकसृष्टिकर्ता देवानीकार्चितः शिवः सिद्धिबुद्धिप्रदश्शान्तो ब्रह्मचारी गजाननः द्वैमातुरो मुरिस्तुत्यो भक्तविघ्नविनाशनः चतुरशक्तिसंयुतः लम्बोधरशूर्पकर्णो हरिब्रह्मविदुत्तमः काव्यो गृहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकलमश स्वयं सिद्ध सिद्धार्चित प्रदाबुज बीजलासक्त वरद शाश्वत वीतभ गधीचक्रीचु चापृत्ीध उत्पल श्रीपतिस्तुतिर्षि कुलाद्रिभेत्ता जटिलश्चंद्रचूडोमरेगयज्ञोपवीति च कलिकल्मषनाशनः स्थूलकण्ठस्वयंकर्ता सामघोषप्रियः परः स्थूलतुण्डो गृह्णीधीर्यो वागीशसिद्धिदायकः दूर्वाभिल्वप्रियकान्तपापहारी समाहितः आश्रितश्रीकरसौम्यो भक्तवाञ्छितदायकः शान्तोच्युतार्च्य शान्तोच्युतार्च्यकैवल्यो सच्चिदानन्दविग्रहः ज्ञानीदयायुतो दान्तो ब्रह्मद्वेषविवर्जितः <coughs> प्रमत्तदैत्यभयदो व्यक्तमूर्तिरमूर्तिमान् शैलेन्द्रतनुजोत्सङ्कलाखेलनोत्सुकामनसः स्वलावण्यसुधासारजितमन्मथविग्रहः नमस्तजगदाधारो मायीमूषकवाहनः रामार्चितो विधिश्चैव श्रीकण्ठोऽभिबुधेश्वरः चिन्तामणिद्वीपपतिः परमात्मा गजाननः कृष्टस्तुष्टप्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुम् यः पूजये धनेनैव भक्त्या सिद्धिविनायकं दुर्वादलौ दलैः बिल्वपत्रैः पुष्पैर्वाचन्दनाक्षतैः सर्वाङ्कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते इति भविष्योत्तरपुराणे विनायक सम्पूर्णम्